ॐ नमो भगवते वासुदेवाय। अथ नवमोऽध्यायः। श्रुतो उवाच इति भीतः प्रजाद्रोहात् सर्वधर्मविवित्सया ततो विनशनं प्रागाद यत्र देवव्रतोपततौ तदा ते भ्रातरः सर्वैः सदस्यैः स्वर्णभूषितैः अन्वगच्छन् रथैर्विप्राव्यासधौम्यादयस्तथा भगवानपि विप्रर्षैरथेन स धनञ्जयः शतैर्व्यरोचत नृपः कुबेर इव गुह्यकैः दृष्ट्वा निपतितं भूमौ दिवश्च्युतमिवामरम् प्रणेमुः पाण्डवा भीष्मं सानुगाः सहचक्रिणां तत्र ब्रह्मर्षयः सर्वे देवर्षयश्च सत्तमौ राजर्षयश्च तत्रासन् द्रष्टुं भरतपुङ्गवम् पर्वतो नारदो धौम्यो भगवान् बादरायणः बृहदश्वो भरद्वाजः सशिष्यो रेणुकासुतः वसिष्ठ इन्द्रप्रमदस्त्रितो गृत्समदोषितः कक्षीवान् गौतमौ त्रिश्चौ कौशिकौथ सुदर्शनः अन्ये च मुनयो ब्रह्मन् ब्रह्मरातादयो मलाः शिष्यैरुपेता आजग्मुः कश्यपाङ्गिरसादयः तान् समेतान् महाभागानुपलभ्य वसोत्तमः पूजयामास धर्मज्ञो देशकालविभागवितौ कृष्णं च तत्प्रभावज्ञ आसीनं जगदीश्वरम् हृदिस्थं पूजयामास माययोपात्तविग्रहम् पाण्डुपुत्रानुपासीनान् प्रश्रय प्रेमसङ्गतान् अभ्याचष्टानुरागाश्रैरन्धीभूतेन चक्षुषा अहो कष्टमहोन्यायं यद्योऽयं धर्मनन्दनाः जीवितुं नार्हथ क्लिष्टं विप्रधर्माच्युताश्रयाः संस्थितेति रथे पाण्डौ पृथा बालप्रजावधूः युष्मत्कृते बहून् क्लेशान् प्राप्तातो कवती मुहुः सर्वं कालकृतं मन्ये भवतां च यदप्रियम् क्षपालो यद्वष्टे लोको वायोरिव घनावलिः यत्र धर्मसुतो राजा गदापाणिर्वृकोदरः कृष्णो स्त्रीगाण्डिवं चापं सुहृत्कृष्णस्ततो विपतौ न ह्यस्य कर्हिचिद् राजन् पुमान् वेदविधितशितं यद्विजिज्ञासया युक्ता मुह्यन्ति कवयोऽपि तस्मादिदं देवतन्त्रं व्यवस्य भरतर्षभौ तस्यानुविहितो नाथ पाहि प्रजाः प्रभो एष वै भगवान् साक्षादाद्यो नारायणः पुमान् मोहयन्मायया लोकं गूढश्चरति वृष्णिषु अस्यानुभावं भगवान् वेदगुह्यतमं शिवः देवर्षिर्नारदः साक्षात् भगवान् कपिलो नृपौ यं मन्यसे मातुलेयं प्रियं मित्रं सुहृत्तमम् अकरोह सचिवं दूतं सौहृदादथ सारथिं सर्वात्मनः समदृशो ह्यद्वयस्यानहङ्कृतेः तत्कृतं मतिवैषम्यं निर्वद्यस्य न क्वचितौ तथाप्यैकान्तभक्तेषु पश्य भूपानुकम्पितं यन्मेषुस्त्यजतः साक्षात् कृष्णौ दर्शनमागतः भक्त्यावेश्य मनो यस्मिन् वाचायन्नाम कीर्तयन् त्यजन् कलेवरं योगी मुच्यते कामकर्मभिः सदेव देवो भगवान् प्रतीक्षतां कलेवरं यावदिदं हिनोम्यहम् प्रसन्नः सारुणलोचनोल्लसन् मुखाम्बुजौ ध्यानपथश्चतुर्भुजः श्रुत उवाच युधिष्ठिरस्तदा कर्ण्यशयानं शरपञ्जरे अपृच्छद्विविधान् ऋषीणां चानुशृण्वताम् पुरुषस्वभावविहितान् यथा वर्णं यथाश्रमम्
वैराग्यरागोपाधिभ्यां माम्नातो भयलक्षणान् दानधर्मान् राजधर्मान् मोक्षधर्मान् विभागशः स्त्रीधर्मान् भगवद्धर्मान् समासव्यासयोगतः धर्मार्थकाममोक्षांश्च सहोपायान् यथा मुने नानाख्यानेतिहासेषु वर्णयामास तत्त्वविदौ धर्मं प्रवदतस्तस्य सकालः प्रत्युपस्थितः यो योगिनश्छन्दमृत्योर्वाञ्छितस्तोत्तरायणः तदोपसंहृत्य गिरः सहस्रणैर्विमुक्तसङ्गं मनयादिपूरुषै कृष्णै लसत्पीतपटे चतुर्भुजै पुरः स्थिते मीलितदृग्व्यधारयतौ विशुद्धया धारणया हता शुभस्तदेक्षयैवास्तु गतायुधव्यथः निवृत्तसर्वेन्द्रियवृत्तिविभ्रमस्तुष्टावजन्यं विसृजन् जनार्दनम् श्रीभीष्मोवाच इति मतिरुपकल्पिता वितृष्णा भगवति शाश्वतपुङ्गवे विभूम्नि स्वसुखमुपगते क्वचिद् विहर्तुं प्रकृतिमुपेयुषि यद्भवप्रवाहः त्रिभुवनकमनं तमालवर्णं रविकरगौरवराम्बरं दधाने वपुरलककुलावृताननाब्जं विजयसखैरतिरस्तु मे नवद्या योधितुरगरजो विधूम्रविश्वक कचलुलितश्रमवार्यलङ्कृतास्यै मम निशितशरैर्विभिद्यमान त्वचि विलसत्कवचैस्तु कृष्ण आत्मा सपदि सखिवचो निशम्य मध्ये निजपरयोर्बलयोरथं निवेश्य स्थितवति परसैनिकायुरक्षणा हितवति पार्थसखैरतिर्ममास्तु व्यवहितकृतनामुखं निरीक्ष्य स्वजनवधाद् विमुखस्य दोषबुद्ध्या कुमतिमहरदात्मविद्यया यश्चरणरतिः परमस्य तस्य मेस्तु स्वनिगममपहाय मतप्रतिज्ञा मृतमधिकर्तुमवप्लुतो रथस्थः धृतरथचरणोऽभ्ययाचलद्गुर्हरिरिव हन्तुमिभङ्गतोत्तरीयः शितविशेखहतो विशीर्णदंशः क्षतजपरिप्लुत आततायिनो मे प्रसभमभिषसारमदवधारथं स भवतु मे भगवान् गतिर्मुकुन्दः विजयरथकुटुम्ब आत्ततोत्रे धृतहयरश्मिनि तच्छ्रिये क्षणीये भगवतिरतिरस्तु मे मुमूर्षोर्यमिह निरीक्ष्य हतागताः स्वरूपम् ललितगतिविलासवल्गुहास प्रणयनिरीक्षणकल्पितोरुमानाः कृतमनुकृतवत्य उन्मदान्धाः प्रकृतिमगन किल यस्य गोपवद्भः मुनिगणनृपवर्यसङ्कुलेन्तः षदशि युधिष्ठिरराजसूयैषाम् अर्हणमुपपेदैक्षणीयो मम दृशिगोचर एष आविरात्मा तमिममहमजं शरीरभाजां हृदि हृदि धिष्ठितमात्मकल्पितानां प्रतिदृशमिव नैकधार्कमेकं समधिगतोऽस्मि विधूतभेदमोहः श्रुतोवाच कृष्ण एवं भगवती मनोवागदृष्टिवृत्तिभिः आत्मन्यातमानमावेश्य सोऽन्तः श्वास उपारमतौ सम्पद्यमानमाज्ञाय भीष्मं ब्रह्मणि निष्कले सर्वे बभूस्ते तूष्णीवयांशीव दिनात्यये तत्र दुन्दुभयो नेदुर्देवमानववादिताः शशंसुः साधवो राज्ञां खातपेतुः पुष्पवृष्टयः
तस्य निर्हरणादेनेशं परे तस्य भार्गवौ युधिष्ठिरः कारयित्वा मुहूर्तं दुःखितो भवतौ तुष्टोर्मुनयो हृष्टाः कृष्णं तद्गुह्यनामभिः ततस्ते कृष्णहृदयाः स्वाश्रमान् प्रययुः पुनः ततो युधिष्ठिरो गत्वा सह कृष्णौ गजाह्वयम् पितरं शान्तयामासौ गान्धारीं च तपस्विनीम् पित्रा चानुमतो राजा वासुदेवानुमोदितः चकार राज्यं धर्मेण पितृपैतामहं विभुः। ॐ जय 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 श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नवमः श्रीनारायणार्पणमस्तु।